मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुध्यातकं शुश्रूषेण्यः मनुष्येभ्यस्तम्मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः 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 सन्नो वातः पवतां मातरिश्वासन्नस्तपतु सूर्यः अहानिशम्भवन्दनस्य रात्रिप्रतिधीयताम् शमुषाणोऽभ्यच्छतु समादित्यमुदेतनः शिवानः सन्दमापावातु मृदैका सरस्वती माते व्योमसन्दृशी इदायैवात्वशिवास्तु मध्वा स्तुमन्तो भूयात्ममावास्तोऽस्मह्याम् वास्तुः स भूयाद्योऽस्मान् वेष्टयम् च वयम् दुष्मः आवातवाहि भेषजं विवातवाहि यद्रपः तगुं हि विश्वभेषजो देवानां दोतय्यसे द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवादपरान्यो वाद यद्रपः गोविन्द ततो वादते गृहे मृतस्य निधिरुहितः ततो नो गोविन्द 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 शम्भोर्मयो भोर्नो मृदोर्प्रण आयोगं शितार्षतु इन्द्रस्य गृहोऽसि तन्त्वा प्रपद्ये स गुस्यास्वः सह यन्मे अस्ति तेन भूप्रपद्ये भुवप्रपद्ये सुभप्रपद्ये भोर्भुवस्सुभप्रपद्ये वायुं प्रपद्ये नार्तां देवतां प्रपद्ये स्मानमाघनं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अंतरिक्षम् अपर्वन्तरं बृहदग्नयः पर्वताश्च ययावातस्वत्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानसाने प्राणापानो मृत्योर्मापातं प्राणापानो मामाशिष्टं मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजां मयि इन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु जुगरक्तभिपरिपातमस्मानरिष्टेभिरस्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामलिति सिन्धुः पृथिवी मदध्यौ तया नक्षत्रा भुवदोति सदा मृधस्तखा तया सजिष्ठया मृदा हस्त्रा सत्यो मदानां मगुम्मिष्टो मत्सदन्दसः दृढाचिदारुजीवसु अभीषणः सखे नाम विदा चरित्रोणां शतं भवास्युतिभिः शतं भवास्युतिभिः अपध्वान्तमोर्नो हैपोद्युजक्षर्मुमुख्यस्मान् हृदये बबद्धान् शन्नो देवीरभिष्टय शन्नो देवीरभिष्टय आपो भवन्तु पेतये शम्योरभिश्रवन्तु नः ॐ पृथिवी शान्ता शाग्निना शान्ता सामे शान्ता सुजगं दमयतु अंतरिक्षगं शान्तं तद्वायुना शान्तो तन्मे शान्तगं सुजगं दमयतु द्यौः शान्ता सादित्येन शान्ता सामे शान्ता सुजगं दमयतु पृथिवी शान्तिरन्तरिक्षगं शान्ति द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशाः शान्ति अग्निः शान्तिर्वायुः शान्तिरादित्यः